ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಕೂಷ್ಮಾಂಡ ತಾಯಿಯನ್ನು ನವರಾತ್ರಿಯ ನಾಲ್ಕನೇ ದಿನ ಪೂಜಿಸಲಾಗುತ್ತದೆ. ಕೂಷ್ಮಾಂಡ ಹೆಸರನ್ನು ಮೂರು ತತ್ವ ಸೇರಿಸಿ ಮಾಡಲಾಗಿದೆ: ಕು, ಊಷ್ಮ ಹಾಗೂ ಅಂಡ. ಕು ಅಂದ್ರೆ ಸ್ವಲ್ಪ, ಊಷ್ಮ ಅಂದ್ರೆ ಬಿಸಿ ಅಥವಾ ವಾರ್ಮ್ ಮತ್ತು ಅಂಡ ಅಂದ್ರೆ ಸೃಷ್ಟಿಯ ಮೂಲ. ಒಟ್ಟಾರೆ ಹೇಳುವುದಾದ್ರೆ, ಕೂಷ್ಮಾಂಡ ಅಂದ್ರೆ ಸೃಷ್ಟಿಯ ಮೂಲ ಮಾತೆ ಮತ್ತು ಯಾರು ಭಕ್ತರ ದೇಹದಲ್ಲಿ ವಾಸಿಸುತ್ತಾರೋ ಅವರೇ ಕೂಷ್ಮಾಂಡ. ಮನುಷ್ಯನ ದೇಹ ಸ್ವಲ್ಪ ಬಿಸಿಯಾಗಿದ್ರೆ ಮಾತ್ರ ಮನುಷ್ಯ ಜೀವಂತವಾಗಿರ್ತಾನೆ. ಮನುಷ್ಯನ ದೇಹ ತಣ್ಣಗಾದ್ರೆ ಆ ದೇಹದಿಂದ ಆತ್ಮ ಅನ್ನುವ ಶಕ್ತಿ ಹೊರಗಡೆ ಹೋಗಿದೆ ಅಂತ ಅರ್ಥ. ಇವತ್ತು ಕೂಷ್ಮಾಂಡ ತಾಯಿಯ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ಸಕಲ ರೋಗ, ಭಯ, ಶೋಕ ಅಂದ್ರೆ ದುಃಖ ಹಾಗೂ ಸರ್ವದೋಷಗಳು ನಾಶವಾಗ್ತವೆ. ತಾಯಿಗೆ ಎಂಟು ಕೈಗಳಿರೋದ್ರಿಂದ ಅವರನ್ನು ಅಷ್ಟಭುಜಾದೇವಿ ಅಂತ ಕೂಡ ಕರೀತಾರೆ. ಈ ಸೃಷ್ಟಿಯ ನಿರ್ಮಾಣದ ಮುಂಚೆ ಎಲ್ಲ ಕಡೆ ಕತ್ತಲೆ ತುಂಬಿತ್ತು. ಆಗ ಆದಿಶಕ್ತಿ ತಾಯಿ ಈ ರೂಪವನ್ನು ತಗೊಂಡು ಬ್ರಹ್ಮಾಂಡವನ್ನು ಸೃಷ್ಟಿಸಿದ್ರು. ಮಾತೆಗೆ ಹಳದಿ ಬಣ್ಣ ಅಂದರೆ ತುಂಬಾ ಇಷ್ಟ. ಹಾಗಾಗಿ ಇವತ್ತು ಪೂಜೆಯ ಸಮಯದಲ್ಲಿ ಹಾಗೂ ಇಡೀ ದಿನ ಹಳದಿ ಬಣ್ಣದ ಬಟ್ಟೆಯನ್ನು ಧರಿಸಿ. ತಾಯಿಗೆ ಅರಶಿನ ಮಿಶ್ರಿತ ಗಂಧದ ಬೊಟ್ಟನ್ನು ಇಡಿ. ಅದರ ಮೇಲೆ ಸ್ವಲ್ಪ ಕುಂಕುಮವನ್ನು ಕೂಡ ಹಚ್ಚಿ. ಹಳದಿ ಬಣ್ಣದ ಹೂವು ಮತ್ತು ಬಳೆಯನ್ನು ಅರ್ಪಿಸಿ. ನೈವೇದ್ಯಕ್ಕೆ ಮಾಲ್ಪುರಿಯನ್ನು ಅರ್ಪಿಸಿ. ನೈವೇದ್ಯಕ್ಕೆ ಅರ್ಪಿಸಿದ ಮಾಲ್ಪುರಿಯಲ್ಲಿ ಸ್ವಲ್ಪ ಮಾಲ್ಪುರಿಯನ್ನು ದೇವಸ್ಥಾನದ ಅರ್ಚಕರಿಗೆ ಕೊಡಿ ಮತ್ತು ಸ್ವಲ್ಪ ಮಾಲ್ಪುರಿಯನ್ನು ನೀವೇ ತಿನ್ನಿ. ಹೀಗೆ ಮಾಡೋದ್ರಿಂದ ಒಳ್ಳೆ ಬುದ್ಧಿ, ಯಶಸ್ಸು ಸಿಗ್ತದೆ ಮತ್ತು ಡಿಸಿಷನ್ ತಗೊಳ್ಳುವ ಕೆಪಾಸಿಟಿ ಹೆಚ್ಚಾಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇದರಲ್ಲಿ ಯಾವುದು ಚಂದ್ರಘಂಟಾ ತಾಯಿಯ ಹೆಸರಲ್ಲ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕಮಲ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಎನ್ ಗಾಯತ್ರಿ. ಗಾಯತ್ರಿಯವರೇ, ನವರಾತ್ರಿಯ 9 ದಿನ ದುರ್ಗಾ ತಾಯಿಯ ಆರಾಧನೆ ಮಾಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಕೂಷ್ಮಾಂಡ ಪದದ ಇನ್ನೊಂದು ಅರ್ಥವೇನು? ಎ ಸೀಗೆಕಾಯಿ, ಬಿ ಕುಂಬಳಕಾಯಿ, ಸಿ ತೆಂಗಿನಕಾಯಿ, ಡಿ ಬಾಳೆಹಣ್ಣು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ತಾಯಿಯಲ್ಲಿ ನಮ್ಮ ದೋಷ ಮತ್ತು ಕಷ್ಟವೆಲ್ಲ ಶೀಘ್ರದಲ್ಲಿ ಪರಿಹಾರವಾಗಲಿ ಅಂತ ಭಕ್ತಿಯಿಂದ ಪ್ರಾರ್ಥಿಸಿ 108 ಬಾರಿ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಕೂಷ್ಮಾಂಡ ಮಾತೆ ನಮಃ" ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। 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 सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च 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 दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च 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 दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च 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 दधाना सुरासम्पूर्णकलशं कूष्माण्डा च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव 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 च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च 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 दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ಧನ್ಯವಾದಗಳು.